जपाकुसुमसङ्काशं काश्यभेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। आदित्याय नमः। ॐ दधिशङ्कतुषाराभं क्षीरोधार्णवसम्भवम् नमामि शशिनं सोमं शम्भोर्मकुटभूषणम्। ॐ सोमाय नमः। ॐ धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। ॐ अङ्गारकाय नमः। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोभेदं तं बुधं प्रणमाम्यहम्। ॐ बुधाय नमः। ॐ देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिबूधं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ बृहस्पतये नमः। हिमकुन्धमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ शुक्राय नमः। नीलाञ्जनसमावासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। श्रीशनैश्चराय नमः। अर्धगायं महावीर्यं चन्द्रादित्यविमर्दनम् सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ॐ राहवे नमः। पलाशपुष्पसङ्काशं तारकाग्रहमस्तघं रौद्रं रौद्रात्मघं घोरम्। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। आरोग्यं प्रददातु नो दिवकरो चन्द्रो यशो निर्मलम् भूतिं भूमिसुतः सुधां सुधनय प्रज्ञां गुरुर्गौरवम्। काव्यकोमलवाग्विलासमधुलं मन्दो मुदं सर्वदा राहुर्बाहुबलं विरोधशमनं केतुकुलस्योन्नतिः। आदित्यादिनवग्रहदेवताभ्यो नमः। केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत्सु समाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारीनृभाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमधुलं तेषामारोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजापीडा तस्कराग्निसमुद्भवा ताः सर्वा प्रशमं यान्ति व्यासो ब्रूतेन संशयः। आदित्यादिनवग्रहदेवताभ्यो नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमो नमः। ॐ शान्तिः शान्तिः शान्तिः।